नमः कामो कामोकार्षीत् कामः करोदिनाहङ्करोमि कामः कर्ताना अहङ्कर्ता कामः कारहितानाहङ्कारहिता एषते काम गामायस्वाहा मन्यरकार्षीत् नमो नमः वन्यरकार्षीन्मन्युः करोदिनाहङ्करोमि मन्युः कर्ताना हङ्गर्ता मन्युःकारहिता न हङ्गारहिता ईषदे मन्यो मन्यवे स्वाहा सर्वगुणसम्पूर्णः सर्वदोषविवर्जितः तदा मृषभो विश्वरूपः समेन्द्रो मेधया स्पृणोतु शरीरं मे विदर्शनम् कर्णाभ्यां भूरिविस्रुवम्

शश्नो औरुव्याणो हस्ता अभ्याश्नोर और वैदज ब्रह्मवर्दायां जामी देवस्पु प्रदमेंश्नो औरुव्याणो हस्ता अभ्याम सरस्वती देवस्य त्यायाभिषिञ्जामि देवस्यत्वाद विदुः प्रथमेणोर्बाहुभ्याभ्या इन्द्रस्येन्द्रियेणेदेवलाय भजामि प्रवादिनम् सोमगुं राजानं वरुणमग्निवन्पारभामहे अदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्वतिम् देवस्य त्वात् प्रसवेस्विन बहुव्याण हता पूर्भुवस्वो भूर्भुवस्वो ऊर्भुवस्वो बिदुम

दीयते पर्यापृक्षुधू वीरुधोदं सूरोहति आदिन्मातॄराविजत्या स्वासुधिरहिं स्यमानवर्भियाविवा आवृधे ॐ यस्ते हे मन्यो विध्वज्रदायगतः भोजं पुष्यति विश्वा मानुषगु मन्युरिन्द्र मन्युरे देवो सा देवो मन्युरोह दावरुण यादवेदाः अभि एहि मन्यतमसस्तवि एनान्तपादा विजा विजाहि शत्रू ऊन् सं हि मन्य अभिभोद्योजा स्वयं गुर्मो अभिमारिजाह भागः सन्नपरे एदो अस्मिदभक्त्रत्वाहरविदश्यह मन्यो अत्र दुर्गीहीणाहं आर्यमेहि अन्याः वज्रिन्नभिमामामामामामामामामामामा वा वृध्वहना वदस्योन् ऋतभोद्यापेहोमि ते तरुणं वधो अग्रामुपा उपां सुप्रा धमामि

सहस्वमन्यो अभिमादिमस्मै रुजन् वृणन् प्रावृणन् रेहि शत्रून् एक अबहु नामाधिमन्यपीडित विषं विषं युधयेदं बेजादे विदेशकृजिन्द्रायुवानवप्रभोस्माकं मन्याधिबाबादेहा आभोद्यादह जाव्रदा जगदः विवरज विबोधमुत्तारम् सन्दृष्टं दनामुभयम् समाकृतमस्मभ्यं वरुणश्च मन्योः श्रद्धा मे दे प्रजा सन्ददातु स्वाहा तिलाकृष्णास्तिलाश्वेतास्तिला सौम्यावशानुगाः तिला पुनन्दुमे भावं यत्किञ्चद्दुरितं मयि स्वाहा चोरस्यान्नमस्राद्धं ब्रह्महा गुरुतल्पगा गोस्तेयगुं सुराबाणं भ्रूणहत्यागुम् युन्दुः स्वाहा श्रीश्च लक्ष्मीश्च पुष्टीश्च कीर्तिं चान्वृण्यताम् ब्रह्मण्यम् बहुपुत्रदाम् श्रद्धा मेदे प्रज्ञादुजातवेदः सन्ददातु स्वाहा प्राणाबानुं यानो दानसमाना मे शुध्यन्ताम् ज्योतिरहं विरजापि पात्मा भूजा स्वाहा वाङ्मनश्चक्षुश्रोत्र जिह्वाघ्रा नरेधो बुद्ध्याभूतिः सङ्कल्पा मे शुध्यन्तां ज्योतिरहं विरजाभि पात्मा सरधिरमेधो मज्जा नायवोऽस्थीनि मे शुध्यन्तां ज्योतिरहं विरजाभि पात्मा भूयस्वाहा क्षीरपाणिपादपार्श्वभृष्टोरुदरजङ्गोवस्थवायवो मे शुध्यन्तां ज्योतिरहं विरजापि पात्मा भूया दत्त स्वाहा उत्तिष्ठपुरुषहरितमिङ्गललोहिदाक्षिदेहि देहि ददा वैदा मे शुद्ध्यन्तां ज्योतिरहं विरजापि पात्मा भूया तु स्वाहाः पृथिव्यावस्ते मे शुद्ध्यन्ताम् ज्योतिरहम विरजावाद स्वाहा शस्पर्श रूपरसगंधा मे शुभ्यंतारहं विरजा पूजा स्वाहा मनोवाग्यायकर्मा मे शुभ्यंताम ज्योतिरहं विरजा पुूजा स्वाहा अव्यक्त भाव ईराहं कारियर योदिराहं विरजा विभात्मा भुजा दुष्वाहं आत्मा में शुद्धिंदा योदिराहं विरजा विभात्मा भुजा दुष्वाहं अंतरात्मा में शुद्धिंदा योदिराहं विरजा विभात्मा भुजा दुष्वाहं परमात्मा में शुद्धिंदा ज्योतिरहम विरजा विभात्मा भूजात स्वाहा शुथे स्वाहा शुक्ति बाजाज स्वाहा विभिट्य स्वाहा ऋग्विधानाय स्वाहा कशो काय स्वाहा शुक्ति बासा मलक्ष्मीर्ना जयाम्यहम अभो दिवस मृद्यं सर्वाद मे आम अन्नमय प्राणमय मनोमय विज्ञानंदमय स्वामे शुद्ध्य ज्योतिरहं विरजा भूयाद स्वाहा अग्नए स्वाहा विश्वभ्यो दिव्य स्वाहा गुरुवाय भूमाय स्वाहा गुरुवक्षितये स्वाहा अच्युतक्षितये स्वाहा अग्नये सृष्टकृते स्वाहा धर्माय स्वाहा अधर्माय स्वाहा अध्य स्वाहा ओजदिवन स्वदिभ्य ब्रह्मदेव वरकारार्तिना श्रीमन मूलरामचंद्र

i ീ വേദവ്യാസേവര വ്യാസമുഷ്ടി ശ്രീ വേദവ്യാസേവര വ്യാസമുഷ്ടി കിരുചിയു നന്ദി വരേന്ദ്ര കനക തനന്താടലു ആനന്ദി മനഗ്യാ ബാബാ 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 ബാ ബാബാ ബക്കുതാര പ്രിയ శ్రీనివాస రాయత్ గోవిందరూ బాగా జగద్గురు శ్రీమన్ మధ్వాచార్యార్చ దిగ్విజయ రామచంద్రదేవరు దశావతార పీఠ శిరపర్శన జగద్గురు శ్రీమన్ ശിരപ്പോ സുദർശനം ഭക്തര മനഗൂത ബലവാനന്ദിഗമാല അഗണിത മുനിഗൃഗശി ഗ്യൂ സൊക്കെ സൊകു തലി ബേഗിതി ಸಂತಾನ ಕೃಷ್ಣ ಪ್ರತಿಮಾ ಸುವರ್ಣಿ ಸರ್ವಸಿದ್ಧ ಉಪಾಸ್ಯ ರಾಘವೇಂದ್ರೀ ಅಘರಾಜನ ಕೃತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳವರು ಉಡುಪಿಗೆ ದಿಗ್ಪೂಜೆ ಮಾಡಿಸಿದಾಗೆ ಅಲ್ಲಿ ಚಂದ್ರಿಕಾ ಗ್ರಂಥಕ್ಕೆ ಪ್ರಕಾಶಂಬ ವ್ಯಾಖ್ಯಾನವನ್ನು ರಚಿಸುವಾಗ ಈ ಶೃಣ ಪ್ರತಿಮೆಯನ್ನು ತಾವೇ ನಿರ್ಮಾಣ ಮಾಡಿ ಶ್ರೀ ಕೃಷ್ಣನ ಸನ್ನಿಧಾನದಲ್ಲಿ ಇಟ್ಟು ಪೂಜಿಸಿ ತಗದುಕೊಂಡು ಬರ್ತಗಂತಹದ್ದು ಸರ್ವಸಿದ್ಧಿಯನ್ನು ಕುಡಿತಗಂತಹದ್ದು ಇದೇ ಕೃಷ್ಣನ ಉಪಾಸನಾ ಬಲದಿಂದ ಸನ್ನಿಧಾನದಲ್ಲಿ ಸರ್ವಸಿದ್ಧಿಯಂತ್ರ ಸಂತಾನ ಯಂತ್ರ ಮತ್ತು ಭೀತಿಯಂತ್ರ ನೋಡುತ್ತಿದ್ದಂತಹ ದೇವ ಪರಂಪರಾ ಪ್ರಾಪ್ತವಾಗಿದೆ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿ ಗೋಪಾಲ ಕೃಷ್ಣೇವುಡಯ್ಯ ಗೋಪಾಲ ವಿಟಲೇಡುಲಾ ಶ್ರೀಲಕುಮೀನಲ್ಲ

ಶ್ರೀ ಸುಭದೇಂದ್ರ ತೀರ್ಥರು ಪ್ರಕಾರ ರಹಿತ ಚಂದ್ರಿಕಾ ಮಂಗಳ ಮಹೋತ್ಸವದ ಸ್ಮರಣೆಗಾಗಿ ಶ್ರೀ ಸುಬಧೇಂದ್ರ ದೀರ್ಥರು ಸಂಸ್ಥಾನಕ್ಕೆ ಸಮರ್ಪಿಸಿದಂತಹ ಸುವರ್ಣಮಯವಾದ ಚತುರ್ಭುಜ ವೇಣು ಗೋಪಾಲಕೃಷ್ಣ ದೇವರು ಶ್ರೀ ಸುಭೇಂದೀರ್ಥ ಚತುರ್ಭುಜ ವೇಣು ಗೋಪಾಲಕೃಷ್ಣ ದೇವರು ಶ್ರೀ ಸುಬುಧೇಂದ್ರ ತೀರ್ಥರಾರ್ಚಿತ ಚತುರ್ಭುಜ ವೇಣು ಗೋಪಾಲಕೃಷ್ಣ ಮೂರ್ತಿ lihana